सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पठेन आसक्तिः। कश्चन बालकः सर्वदा विद्यालयं प्रति विलम्बेन आगच्छति स्म। तथापि अध्ययेन तु सः अन्ये छात्राः इव एव आसीत्। कश्चित् तु सः अन्यान् अपि अतिसेते स्म। अतः कदाचित् सः बालकः प्रतिदिनम् इव विद्यालयं विलम्बेन एव आगतवान्। किन्तु विशेषः नाम तस्मिन् दिने तस्य वस्त्राणि पुस्तकानि च छिन्नानि आसन्। सः बालः यदा द्वारसमीपम् आगतवान् तदा अध्यापकः तर्जितवान्, भोः अन्तः मा आगच्छ, इतः पूर्वं मया बहुधा सूचना दत्ता, तथापि त्वं विलम्बेन एव आगच्छन् असि। दण्डनं विना स्वभावे परिष्कारः न भवेत्। अतः अद्य तुभ्यं मया कक्ष्यायां प्रवेशः न दीयते इति। सः छात्रः म्लानमुखः सन् कक्ष्यातः बहिः एव अतिष्ठत्। प्रथमावधिः समाप्तः। अध्यापकः कक्ष्यातः बहिः आगतवान्। दिष्टतः बालकस्य हस्ते पुस्तकलेखन्यौ आस्ताम्। अध्यापकः तेन लिखितं प्रत्यक्षरं परिशीलितवान्। कक्ष्यायां ये ये अंशाः बोधिताः ते सर्वे अंशाः पुस्तके लिखिताः आसन् तेन। एतत् दृष्ट्वा अध्यापकः नितरां सन्तुष्टः जातः। सः तं छात्रम् अपृच्छत्, किमर्थं विलम्बेन आगच्छसि प्रतिदिनम् अपि इति। तदा सः छात्रः क्षमायाचनस्वरेण अवदत्, श्रीमन्, मम ग्रामः इतः 8 किमी दूरे अस्ति। ततः पादाभ्याम् एव आगच्छामि अहम्। कश्चित् मया गृहकार्ये मातुः साहाय्यम् अपि करणीयं भवति। समये उपस्थातुम् अहं प्रयासं तु करोमि, तदापि विद्यालयप्राप्तौ कदाचित् विलम्बः भवति एव। किं करवाणि इति। एवं वदतः तस्य छात्रस्य नेत्रे आर्द्रे जाते आस्ताम्। तस्य श्रवणात् अध्यापकस्य हृदयम् अपि दयार्द्रं जातम्। सः तं छात्रं कक्षायाः अन्तः आहूय तदीये स्थाने तम् उपवेश्य, वत्स, कक्ष्यातः बहिः स्थित्वा अपि त्वं सम्यक् एव पाठं श्रुतवान्, त्वया लिखितवान् अपि। यावत् त्वया अवगतं तावत् अन्यैः छात्रैः न अवगतम्। इतः परं विद्यालयं समये आगन्तुं विशेष प्रयासं कुरु। अध्ययेन आसक्तिं मा परित्यज इति बोधयित्वा तस्य सान्त्वनं कृतवान्। सः बालः एव अस्माकं देशस्य भूतपूर्वराष्ट्रपतिः मान्यः K.R. नारायणन् वर्यः।